हरि ओम्। सर्वेभ्यो नमः। प्रश्नोत्तरविधिना लघुसिद्धान्तकौमुद्याः अध्ययनं कुर्मः। गव्यम् इत्यत्र केन सूत्रेण अवादेशः? वान्तोयि प्रत्यये एचोयवायावः अध्वपरिमाणे च इको यणचि। वान्तोयि प्रत्यये गोयम् इति विच्छेदे यकारादौ प्रत्यये परे ओकारस्य स्थाने अवादेशः। यम् इति यकारादिः प्रत्ययः वर्तते। गोपयसोर्यत् इत्यनेन सूत्रेण यत् प्रत्ययः गौर्विकारः गव्यम् इति अर्थः। वान्तोयि प्रत्यये इति सूत्रे कति पदानि? एकं, द्वे, त्रीणि, चत्वारि। त्रीणि। वान्तः प्रथमान्तं इ सप्तम्यन्तं प्रत्यये सप्तम्यन्तं त्रिपदमिदं सूत्रम्। वान्तः इत्यत्र कः समासः? द्वन्द्वः, द्विगुः, बहुव्रीहिः, तत्पुरुषः बहुव्रीहिः। विग्रहं पश्यामः। व अन्ते यस्य सः वान्तः। व अन्ते यस्य सः वान्तः। वान्तः इति पदेन कस्य बोधो भवति? आय इत्यस्य, आय इत्यस्य, इक् इत्यस्य, अव आव इत्यनयोः। अव आव इत्यनयोः बोधः भवति वान्तपदेन। वान्तोयि प्रत्यये इति कीदृशं सूत्रम्? नियमसूत्रम्, विधिसूत्रम्, अधिकारसूत्रम्, संज्ञासूत्रम्। वान्तोयि प्रत्यये विधिसूत्रम्। गव्यूतिः इति कस्य वार्तिकस्य उदाहरणम्? शकन्ध्वादिषु पररूपं वाच्यं यणप्रतिषेधो वाच्यः ऋते च तृतीया समासे अध्वपरिमाणे च गव्यूतिः। गोयूतिः गोशब्दात् यूति शब्दपरे अवादेशः अध्वपरिमाणे अर्थे, अर्थात अध्वं नाम मार्गः, परिमाणं मापनं, मार्गस्य मापने अर्थे अवादेशः भवति। गुणसंज्ञासूत्रं किम्? आद्गुणः, अदिङ्गुणः, इको गुणवृद्धि, सार्वधातुकार्धधातुकयोः। गुणसंज्ञासूत्रं किम्? अदिङ्गुणः। आद्गुणः तु गुणविधायकसूत्रमस्ति, विधिसूत्रमस्ति। गुणसंज्ञासूत्रं तु अदिङ्गुणः। अदिङ्गुणः इति सूत्रे कति पदानि? एकं, द्वे, त्रीणि, चत्वारि। द्वे पदे स्तः। अदिङ् इति प्रथमान्तं, गुणः इति प्रथमान्तं, द्विपदमिदं सूत्रम्। अदिङ् इत्यत्र कः समासः? द्वन्द्वः, द्विगुः, बहुव्रीहिः, तत्पुरुषः। द्वन्द्वः। विग्रहं पश्यामः। अत् च एङ् च इति अदिङ् द्वन्द्वसमासः। अत् इत्यस्य कः अर्थः? अत् प्रत्याहारः, ह्रस्वः आ, पंचमी विभक्तिः, अथवा अत् इत्यस्य कः अर्थः? ह्रस्वः अकारः इत्यस्य अर्थः। अदिङ्गुणः इति कीदृशं सूत्रम्? नियमसूत्रं, विधिसूत्रम्, अधिकारसूत्रं, संज्ञासूत्रम्। अदिङ्गुणः कीदृशं सूत्रम्?
संज्ञासूत्रम् गुणसंज्ञां करोति। तपरः समकालस्य बोधकः इति नियमः केन सूत्रेण क्रियते? तपरः समकालस्य बोधकः अदेङ्गुणः इको गुणवृद्धि तपरस्तत्कालस्य अनचि च तपरस्तत्कालस्य इति सूत्रेण अयं नियमः क्रियते यत् तपरः समकालस्य बोधकः। तपरस्तत्कालस्य इति सूत्रे कति पदानि? 1 2 3 4 द्वे पदे स्तः। के द्वे पदे? तपरः इति प्रथमान्तं तत्कालस्य इति षष्ठ्यन्तं द्विपदमिदं सूत्रम्। तपरः इत्यत्र कः समासः? द्वन्द्वः कर्मधारयः च द्विगुः बहुव्रीहिः तत्पुरुषः बहुव्रीहिः च। तपरः इत्यत्र कः समासः? तत्पुरुषः बहुव्रीहिः च। कथं पश्यामः? तात्परः तवर्णात् परः इति तपरः पंचमी तत्पुरुषः। तः परो यस्मात् सः तवर्णः परः यस्मात् सः तपरः इति बहुव्रीहिः समासः। द्विविधः समासः अत्र वर्तते। धन्यवादः। नमो नमः। जयतु संस्कृतं, जयतु भारतम्।